लोभः पापस्य कारणम् शत्रि प्रत्ययः। प्राचीन काले कस्मिनश्चित् देशे एकः नृपः अवसत्। तस्य नाम यशपालः इति आसीत्। सः स्वभावेन अति लोभी आसीत्। सः सर्वेषु नृपेषु धनवत्तमः भवितुम् इच्छति स्म। एकदा तस्य प्रासादम् एकः महर्षि आगच्छत्। राज्ञा मुनेः सेवा सत्कारः कृतः। येन प्रसन्नः भूत्वा महर्षि राजानम् अवदत्। अहं तव सेवा सत्कारेण अति प्रसन्नः अस्मि। किमपि एकं वरं याचस्व। नृपः करं बद्ध्वा अवदत्। भगवन्, यदि भवान् मम सेवया संतुष्टः तर्हि अहं यस्यापि पदार्थस्य स्पर्शं कुर्याम् तत् सुवर्णं भवतु इति वरं यच्छतु। मुनिः अपि एवमेव भवतु कथयित्वा ततः अगच्छत्। राजा अपि वरं प्राप्य अतीव प्रसन्नः अभवत्। सः महर्षेः वचनं परीक्षितुम् उत्सुकः अभवत्। समयं व्यर्थं न यापयन् सः तत्क्षणमेव तत्र स्थितानि वस्तूनि एकैकं कृत्वा अस्पृशत्। सर्वाणि वस्तूनि सौवर्णानि अभवन्। एतत् पश्यतः तस्य कृष्ण अवर्धत्। लोभी राजा प्रासादस्य सर्वाणि वस्तूनि अस्पृशत्। सर्वत्र स्वर्णेन आभया आभासितं प्रासादं पश्यन् सः आह्लादितः जातः। श्रान्तः नृपः पिपासितः अभवत्। सेवकेन जलम् आनीतम्। यथैव नृपः जलं पातुं पात्रं स्पृशति स्म, तथैव जलेन सहितं पात्रम् अपि स्वर्णपिण्डे परिवर्तितं जातम्। एवं सः जलं पातुं भोजनं खादितुमपि च असमर्थः अभवत्। तस्मिन्नेव काले क्रीडन्ती तस्य पुत्री तत्रागच्छत्। यदैव सः तस्याः शिरः स्नेहेन स्पृशति स्म, सापि स्वर्णस्य प्रतिमा सञ्जाता। अधुना यशपालः उच्चैः विलापम् अकरोत् तं महर्षिं चास्मरत्। भाग्यवशेन सः एव महर्षिः तत्रागच्छत्। रुदन् नृपः तस्य महर्षेः चरणयोः पतित्वा दत्तं वरं निवारयितुम् अकथयत्। मुनिः अवदत्, अधुना तु त्वं धनवत्तमः असि, किमर्थं रोदिषि? नृपः अवदत्, अहं बुभुक्षितः पिपासितः च अस्मि। मम पुत्री अपि सुवर्णमयी जाता। अधुना अहं धनं न इच्छामि। मुनिः अपि दयां कृत्वा एवमस्तु कथयित्वा निर्गच्छत्। राज्ञः सर्वाणि वस्तूनि पुत्री च स्वां स्वां प्रकृतिं प्राप्नुवन्। अन्ततः राज्ञा अपि धनस्य तृष्णा त्यक्ता। सत्यमेव उक्तम्, लोभात् क्रोधः प्रभवति, लोभात् कामः प्रजायते। लोभान् मोहश्च नाशश्च लोभः पापस्य कारणम्।